ॐ श्रीगुरुभ्यो नमः हरि ओम् आदित्यहृदयमु ततो युद्धपरिस्रान्तं ततो युद्धपरिस्रान्तं समरे चिन्तया स्थितं समरे चिन्तया रावणञ्चाग्रतो दृष्ट्वा दृष्ट्वा युद्धाय समुपस्थितं युद्धाय समुपस्थितम् ततो युद्धपरिस्रान्तं समरे चिन्तया स्थितम् रावणञ्चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम् दैवतैश्च समागम्या दैवतैश्च समागम्या द्रष्टुमभ्यागतोरणं द्रष्टुमभ्यागतोरणम् उपागम्या ब्रवीद्रामा उपागम्याद्ब्रवीद्राम अगस्त्यो भगवान् ऋषिः अगस्त्यो भगवान् ऋषिः दैवतैश्च समागम्य द्रष्टुमभ्यागतोरणम् उपागम्याद्ब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः राम राम महाबाहो राम राम राममहाबाहो शृणुगुह्यं सनातनं शृणुगुह्यं सनातनं येन सर्वानरीन् वत्स येन सर्वानरीन् वत्स समरे विजयिष्यसि समरे विजयिष्यसि राम राम महाबाहो शृणुगुह्यं सनातनं येन सर्वानरीन् वत्स समरे विजयिष्यसि आदित्यहृदयं पुण्यम् आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं सर्वशत्रुविनाशनं जयावहं जपेन् जयावहं जपे नित्यम् अक्षय्यं परमं शिवम् अक्षय्यं परमं शिवं सर्वमङ्गलमाङ्गल्यं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम् आयुर्वर्धनमुत्तमं सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनं चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमं रश्मिमन्तं समुद्यन्तं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरं भास्करं भुवनेश्वरं रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम् सर्वदेवात्मको ह्येष सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः तेजस्वी रश्मि रश्मिभावनः एष देवासुरगणान् एष देवासुरगणान् लोकान् पातिगभस्तिभिः लोकान् पातिगभस्तिभिः सर्वदेवात्मको ह्येष तेजस्वी रश्मिभावनः एव देव एष देवासुरगनान् देवा लोकान् पातिगभस्तिभिः एष ब्रह्मा च विष्णुश्च एष ब्रह्मा च विष्णुश्च शिवस्कन्दः प्रजापतिः शिवस्कन्दः प्रजापतिः महेन्द्रो कालो महेन्द्रो धनदःकालो यमः सोमो ह्यपां पतिः च विष्णुश्च शिवस्कन्दः प्रजापतिः महेन्द्रो धनदःकालो यमः सोमो ह्यपां पतिः पितरो वसवः साध्या पिसरो पितरो वसवः पितरो वसवः अश्विनौ मरुतो मनुः अश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राणा वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः ऋतुकर्ता प्रभाकरः पितरो वसवः साध्या अश्विनौ मरुतो मनुः पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजाप्राण ऋतुकर्ता प्रभाकरः आदित्यः सविता सूर्यः आदित्यस्सविता सूर्यः खगः पूषा गभस्तिमान् खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः हिरण्यरेता दिवाकरः आदित्यस्सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भाणुर्हिरण्यरेता दिवाकरः हरिदश्वसहस्रार्चि हरिदश्वसहस्रार्चि सप्तसप्तिर्मरीचिमान् सप्तसप्तिर्मरीचिमान् तिमिर् तिमिरोर्मथनः शुम्भु तिमिरोमथनः शुम्भु त्वष्टा मार्ताण्ड अंशुमान् त्वष्टा मार्ताण्ड अंशुमान् हरिदश्वसहस्रार्चिस्सप्तर सप्तसप्तिर्मरेचिमान् तिमिरोमथनशम्भुस्त्वष्टा मार्ताण्ड अंशुमान् हिरण्यगर्भः शिशिरस् शिर तपनो भास्करो रविः तपनो भास्करो रविः अग्निगर्भोऽधिथेः पुत्रः अग्निगर्भोऽधिथेः पुत्रः शङ्खः शिशिरनाशनः शङ्खः शिशिरणाशनः हिरण्यगर्भः शिशिरस्तपनो भास्करो रविः अग्निगर्भोऽतिथेः पुत्रः शङ्खशिशिरणाशनः व्योनमनाथस्तमोभेदे व्योनमनाथस्तमोभेदे ऋग्यजुस्सामपारगः ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो घनवृष्टिरपां मित्रो विन्ध्यवीथीः प्लवङ्गमः विन्ध्यवीथिः प्लवङ्गमः व्योनमनाथस्तमो भेदे ऋग्यजुस्सामपारगः घनवृष्टिरपा मित्रो विन्ध्यवीथिः प्लवङ्गमः आतपीमण्डली मृत्युः आतपीमण्डली मृत्युः पिङ्गलस्सर्वतापनः पिङ्गलस्सर्वतापनः कपिर्विश्वो कविर्विश्वो महातेजा कविर्विश्वो महातेजा रक्तस्सर्वभवोद्भवः रक्त सर्वो सर्वभवोद्भवः सर्व... आतपी मण्डली मृत्युः पिङ्गलस्सर्वतापनः महातेजा रक्तस्सर्वभवोद्भवः नक्षत्रग्रहताराणाम् नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः अधिपो विश्वभावनः तेजसामपि तेजस्वी तेजसामपि तेजस्वी द्वादश आत्मान्नमोऽस्तु ते द्वादश आत्मान्नमोऽस्तु ते नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः नक्षत्रग्रहताराणामधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादश नमोस्तुते ते नमः पूर्वाय गिरये नमः पूर्वाय गिरये पश्चिमे गिरये नमः पश्चिमे गिरये नमः ज्योतिर्गणानां पतये ज्योतिर्गणानां पतये दिनाधिपतये नमः दिनाधिपतये नमः नमः नमाह पूर्वाय गिरये पश्चिमे गिरये नमः ज्योतिर्गणानां पतये दिनाधिपतये नमः जयाय जयभद्राय जै जयाय जयभद्राय जै हर्यस्वाय नमो नमः हर्यस्वाय नमो नमः नमो नमः नमो नमः सहस्रांशो नमो नमः सहस्रांशो आदित्याय नमो नमः आदित्याय नमो नमः जयाय जय भद्राय हर्यश्वाय नमो नमः नमो नमः सहस्रांशो आदित्याय नमो नमः नम उग्राय वीराय नम उग्राय वीराय सारङ्गाय नमो नमः सारङ्गाय नमो नमः नमः पद्मप्रबोधाय नमः पद्मप्रबोधाय नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः मार्ताण्डाय नमो नमः नमः उग्राय वीराय सारङ्गाय नमो नमः नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः ब्रह्मेशानाच्युतेशाय ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे सूर्या सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय भास्वते सर्वभक्षाय रौद्राय वपुषे नमः रौद्राय वपुषे नमः ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः तमोघ्नाय हिमघ्नाय तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने तमो शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः ज्योतिषां पतये नमः तमोघ्नाय हिमघ्नाय शत्रुघ्नाय अमितात्मने कृत कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः तप्तचामीकराभाय तप्तचामकराभाय वह्नये विश्वकर्मणे वह्नये विश्वकर्मणे तमोनाय नमस्तमो नमो नमस्तमोनय नमस्तमो रुचये ऋचिए लोकसाक्षिनेचोकसाक्षिने तप्तचा कराय वह विश्वर्मणे नमस्तमोघ्नाय रुचये लोकसाक्षिने नाशयत त्येष वैभूतं नाशयत्येष वैभूतं तदेव सृजति प्रभुः तदेव सृजति प्रभुः पायत्येष तपत्येष पायत्येष तपत्येष वर्षत्येष गभस्तिभिः वर्षत्येष गभस्तिभिः नाशयत्येष वैभूतं तदेव सृजति प्रभु पायत्येश तपत्येश वर्षत्येश गभस्ति एष सुप्तेषु जागर्ति एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः भूतेषु परिनिष्ठितः एष एव अग्निहोत्रं च एष एव अग्निहोत्रं च फलं चैव अग्निहोत्रिणां फलं चैवनिहोत्रिणाम् एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष एवाग्निहोत्रं च फलं चैव अग्निहोत्रिणां वेदाश्चक्रतवश्चैव वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च क्रतूनां फलमेव च यानि कृत्यानि लोकेषु यानि कृत्यानि लोकेषु सर्व एष रविः प्रभुः सर्व एश रविः प्रभुः वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च यानि कृत्यानि लोकेषु सर्व एषरविः प्रभुः एनमापत्सु कृच्छ्रेषु एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् कीर्तयः कीर्तयन् पुरुषः कश्चित् नावसीदति राघवः नावसीदति राघवा नावसीदति राघवा नावसीदति राघव एनमापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चिन्नावसीदति राघव पूजयस्त्वैनमेकाग्रो पूजयस्त्वैनमेकाग्रो देवदेवं जगत्पतिं देवदेवं जगत्पतिं एत एतत्त्रिगुणितं जत्वा एतत्त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि युद्धेषु विजयिष्यसि मेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जत्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि रावणं त्वं वधिष्यसि एवमुक्त्वा तथा गस्त्यो एवमुक्त्वा तदागस्त्यो जगामचयथा गतं जगामचयथा गतम् अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तथा एवमुक्त्वा तदागस्त्यो जगामचयथा गतिं जगामच यथा गतम् अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि एवमुक्त्वा तथा तदागस्त्यो जगाम च एतच्छ्रुत्वा महातेजाः एतच्छ्रुत्वा महातेजाः नष्टशोको भवत्तदा नष्टशोको भवत्तदा धारयामास सुप्रीतो धारयामास सुप्रीतो राघवः प्रयत आत्मवान् राघवः प्रयत आत्मवान् एतत् श्रुत्वा महातेजाः नष्टशोकोऽभवत्तदा धारयामास सुप्रीतो राघवः प्रयत आत्मवान् आदित्यप्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् आदित्यप्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्यशुचिर् शुचिर्भूत्वा त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान् धनुरादाय वीर्यवान् आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान् त्रिराचम्य शुचिर्भूत्वा धनुराधाय वीर्यवान् रावणं प्रेक्ष्य हृष्टात्मा रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपाग समुपागमत् युद्धाय समुपागमत् सर्वयत्नेन महता सर्वयत्नेन महता वधे तस्य वधे तस्य धृतो भवत् वधे तस्य धृतो भवत् रावणं प्रेक्ष्य हृष्टात्मा युद्धाय समुपागमत् सर्वयत्नेन महता वधे तस्य भवत् अथ निरीक्ष्य रामम् अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः मुदितमनाः परमं प्रहृष्यमानः परमं प्रहृष्यमानः निशिचरपतिसंशयं निशिचरपतिसंशयं विदित्वा विदित्वा सुरगणमध्यगतो सुरगणमध्यगतो वचस्त्वरेति वचस्त्वरेति अथ रविरवदन्निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमानः निशिचरपतिसंशयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति इति श्रीमद् रामायणे युद्धकाण्डे सप्तोत्तरशप्त सप्तोत्तरशततमः सर्गः समाप्तम् आदित्यहृदयं समाप्तं, आदित्य समाप्तं। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि श्रीमन्नारायणायेति समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवा नारायण नमोऽस्तु ते ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु स्वस्ति